ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातिरतरचार्तेष्वभिघ्नस्वराट् तेने ब्रह्मकृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृतां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुगमुखादमृतद्रवसंयुधं पिबद भागवतं रसमालयं मुहुरघोरसिगा भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुहाव पुत्रेदि तन्मयतयो तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानदोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपमतितीर्षदां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनाम्। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोऽभिनशदैर्गायन्ति यं सामगाः। ध्यानावस्थितदरोदमनसा पश्यन्ति यं योगिनो यस्यादं न विदुःसुरा असुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारगः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। भूधर्महद्भिर्य इमा पुरो विभुको निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं कृषिष्ट भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ चतुर्दशोऽध्यायः। मैत्रेय उवाच भृग्वादयस्ते मुनयो लोकानां क्षेमदर्शिनः गोप्तर्यः सदि वै नृणां पश्यन्तः पशुसाम्यदां वीरमादरमाहूय सुनीतां ब्रह्मवादिनः प्रकृत्य सम्मदं वेनम् अभ्यषिञ्जन् पदिं भुवः श्रुत्वा नृपासनगदं वेनमत्युग्रशासनम् निलिल्युद्धः सर्वस्य सद्यः सर्पत्रस्ता इवाखवः स आरूढन्नृपस्थान उन्नतोष्टविभूतिभिः अवमेने महाभागान् स्तब्धः सम्भावितस्वतः एवं मदान्ध उत्स्कितो निरङ्कुश इव द्विपः पर्यटन् रथमास्थाय कम्बयन्निवरोदसी न यष्टव्यं न दातव्यं न होतव्यं द्विजा क्वचित् इति न्यवाराय धर्मं भेरीकोशेन सर्वशः वेनस्यावेक्ष मुनयो दुर्वृत्तस्य विचेष्टितं विमृश्य लोकव्यसनं कृपयोजुस्म सत्रिणः अहो वयदप्राप्तं लोकस्य व्यसनं महत् दारुण्युग्भयदो दीप्त इव तस्करपालयोः अराजकभयादेश कृतो राजा तदर्हणः ततोऽप्यासीत् भयं त्वद्य कथं स्यात् स्वस्ति देहिनाम् अकीरिव पयपोषक पोषकस्याप्यनर्थभृद् वेन प्रकृत्यैव खल सुनीराधा गर्भसम्भवः निरूपित प्रजापाल सजिङ्खासदिव प्रजाः तदापि सान्द्वये मामुं नास्मां सत्तत्पादकं स्पृशेत् तद्विद्वद्भिरसद्वृत्तो वेनोऽस्माभिकृतो नृपः सान्विदो यदि नो वाच
न ग्रहीष्यत्य धर्मकृत लोकधिक्कारसन्दक्तं दहिष्यामस्मदेजसाम् एवमद्यवसायैनं मुनयो गूढमन्यवका उपव्रजां ब्रुवन्वेनं सान्त्वयित्वा च सामभिः मुनय ऊचुः नृपवर्य निबोधयित ज्ञापयाम भोगो आयुश्रीबलकीर्तीनां तव तादविवर्धनं धर्म आचरित पुंसां वाङ्मनः बुद्धिभिः लोकान् विशोकान् वितरत्यदानन्द्यमंसिगां सदे मा विनश्रेश्वरा प्रजानां क्षेमलक्षणक यस्मिन् विनष्टे नृपतिरैश्वर्यादवरोहति राजन्नः सा त्वमाद्वेभ्य चोराभिद्य प्रजा नृपक रक्षन् यदा बलिं गृह्णन् निगप्रेत्यच्च मोदते यस्य राष्ट्रे पुरे चैव भगवान् यज्ञपूरुषः युज्यते स्वेन धर्मेण जनैर्वर्णाश्रमान्वितैः तस्य राज्ञो महाभाग भगवान् भूतभावनः परितुष्यति विश्वात्मा तिष्ठतो निजशासने तस्मिन् तुष्टे किमप्राप्यं जगदामीश्वरेश्वरे लोकासपालाहे तस्मै हरन्ति बलिमादृताः तं सर्वलोकानमरज्ञज्ञसङ्ग्रहं त्रयीमयं द्रव्यमयं तपोमयं यज्ञैर्विचित्रैर्यज्जदो भवायते राजन् स्वदेशाननुरोधमर्हसि यज्ञेन युष्मद्विषये द्विजादिभिर्विधायमानेन सुराकलय कलाहरे स्विष्टा सुतुष्टा प्रदिशन्ति वाञ्छितं तद्देळनं नार्हसि वीरचेष्टितुं वेन उवाच बालिशा वदयूयं वा अधर्मे धर्ममानिनः ये वृत्तिदं पतिं हित्वा जारं परिपतिमुपासते अवजानन्त्यमी मूढा नृपरूपिणीमीश्वरं नानुविन्दन्ति तेद्भद्रम् इह लोके परत्र च को यज्ञपुरुषो नाम यत्र वो भक्तिरीदृशी भक्तृस्नेहविदूराणां यदाचारे कुयोषितां विष्णुर्विरिञ्जो गिरिश इन्द्रो वायुर्यमो रविः पर्जन्यो दनदः सोमः क्षितिरग्निरपां पतिः एते चान्ये च विबुधाः प्रभवो वरशापयोः देहे भवन्ति नृपते सर्वदेहमयो नृपः तस्मान् मां कर्मभिर्विप्रा यजध्वं कथमत्सराः बलिं च मह्यं हरत मत्तोऽन्यक्रोरुभुक् पुमान् मैत्रेय उवाच इत्थं विपर्ययमतीं पापीयानुपदं गतः अनुनीयमानस्तद्या चाम्न चक्रे भ्रष्टमङ्गलः इति ते सत्कृतास्तेन द्विजा पण्डितमानिनां भग्नायां भव्ययाज्ञायां तस्मै विदुरचुक्रुदुः हन्यतामेष पाप प्रकृति दारुणः जीवन् जगदथा वेवाशु कुरुदे भस्मसा ध्रुवं नायमर्हत्य सद्वृत्तो नरदेव वरासनं योधि यज्ञपदिं विष्णु विन्निदन्त्यत्यन पत्रपः को वैनं परिचक्षीद वेनमेदमृदे शुभं प्राप्त ईदृशमैश्वर्यं यदनुग्रहभाजनः इत्थं व्यवसिता हन्तुं ऋषयो रूढमन्यवः निजज्ञुर्हुं कृतैर्वेनं हदमच्युतनिन्दया ऋषिभिः साश्रमदपदं गदे पुत्रकळेबरं सुनीता पालयामास विद्यायोगेन शोचति एकदा मुनयस्ते तु सरस्वत्सलिलाप्लुताः हुत्वाग्निर्सत्कदा उपविष्टाः सरित्तडे वीक्षोतिस्तां सदोल्पादां नार्हुर्लोकभयङ्करान् अप्यभद्रमनाधाय भस्युभ्यो न भवेद्भुवः एवं मृश्यन् दर्शयो दावदां सर्वतो दिशं पांसु समुत्थितो भूरि चोराणाम् अभिलुब्धदां तदुपद्रवाज्ञाय लोकस्य वसुलुम्बदां भर्तरूपरते तस्मिन् अन्योन्यं च जिघांसताम् चोरप्रायं जनपदं हीनसत्त्वमराजकं लोकानावारयन् शक्ता अभित्तदोषदर्शिनः ब्राह्मणः सम्मदृक्षान्तो दीनानां समुपेक्षकः स्रवते ब्रह्म सत्तस्यामि भिन्नभाण्डात्पयो यथा
नागस्य वंशो राजर्षे एष संस्थातुमर्हति अमुकवीर्यानि कृपा वंशेऽस्मिन् केशवाश्रयाः विनिश्चित्यैव मृषयो विपन्नस्य महीपतेः मम धुरूरं तरसा तत्रासीत् बाहुको नरक काककृष्णोति ह्रस्वाङ्गो ह्रस्वबाहुर्महाहनुः ह्रस्वपानिर्मग्ना साग्रो रक्ताक्षत्रामम्रमजूर्दजः तं तु ते वनदं दीनं किं करोमीति वादिनं निषीदेत्यब्रुवंस्ताद स निषादस्तदोऽभवत् तस्य वंशास्तु नैषादा गिरिकाननगोचराः येनाहरज्ञजायमानो वेन कल्मषमुल्बणम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुचरिते निषादोत्पत्तिर्नाम चतुर्दशोऽध्यायः। श्रीकरे नमः श्रीकरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते। थैंक यू।